गणेशप्रातः स्मरणम् प्रातः स्मरामि गणनाथमनाथबन्धुम् सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादि आखण्डलादि सुरणायकवृन्दव्यम् प्रातर्नमामि चतुरान वञ्जमानम् इच्छानुकूलमखिलम् च वरम् ददानम् तम् तुन्दिलम् यज्ञसूत्रम् पुत्रं विलासचतुरम् शिवयोः शिवाय शिवयोः शिवाय प्रातर्भजाम्य भजदम् खलु भक्तशोकादावानलम् गणविभुं वरकुञ्जरास्यम् अज्ञानकानन विनाशन हव्यमाहम् उत्साहवर्धनमहम् सुतमेश्वरस्य उत्साहवर्धनमहम् सुतमेश्वरस्य श्लोकत्रयमिदम् पुण्यम् सदा साम्राज्यदायकम् प्रातरुद्धाय सततम् यः पठेत् प्रेतः पुमान् आ